विषये इदानीं पश्यामः। तस्यापि अवयवेभ्यः भेदः अभेदो वा इति विकल्पे भेदं समवायसम्बन्धम् अवयवगुणेभ्यश्च तत्र विशेषगुणानाम् उत्पत्तिम् आचक्षते वैशेषिकाः। अवयवेभ्यः अवयविनः भेदः भवति वा न वा इति विचारः। तत्र अवयवेभ्यः भेदः अभेदो वा इति विकल्पः। तत्र भेदं समवायसम्बन्धम् अवयवगुणेभ्यः च विशेषगुणानाम् उत्पत्तिम् आचक्षते। विषयद्वयम् अत्र उक्तमस्ति। अवयव अवयविनोः परस्परं भेदः, अवयव अवयविनोः परस्परं भेदः, अयञ्च भेदः समवायसम्बन्धस्वीकारेण भवति। यदि भेदः स्वीक्रियते तर्हि सम्बन्धो वक्तव्यः विशिष्टबुद्धेः कृते। यदि अभेदः भवति तदा विशिष्टबुद्धिः न भवति। यदि दण्डः पुरुषश्च अभिन्नौ तर्हि दण्डविशिष्टः पुरुषः इति बुद्धिः न भविष्यति। विशिष्टबुद्धिः तत्र भवति। तत्र विशिष्टबुद्धिनियामकः सम्बन्धः समवायसम्बन्धः। अनन्तरम् अवयवगुणेभ्यः तत्र विशेषगुणाः जायन्ते। अवयविनी रूपरसादयः अवयवगुणेभ्यः जायन्ते। तत्र विशेषगुणाः इत्युक्तम्। तन्तुरूपात् पटरूपं जायते, कपालरूपात् घटरूपं जायते। विशेषगुणः इति किमर्थम् उक्तं? संयोगः भवति, घटस्य पटस्य संयोगः भवति। सः संयोगः घटे भवति। तत्र कपालसंयोगः न कारणं। कपालसंयोगात् घटसंयोगः भवितुम् अर्हति, परन्तु सर्वत्र घटसंयोगं प्रति कपालसंयोगः कारणमिति नास्ति। अत एव विशेषगुणानाम् इत्युक्तम्। रूपं, गन्धः, रसः, स्पर्शः, स्नेहः, सांसिद्धिको द्रवः, बुद्ध्यादिभावनान्ताश्च शब्दो वैशेषिको गुणः इति विशेषगुणानां तत्र निर्देशः वर्तते। तेषां विषये एव कारणगुणात् कार्यगुणः भवति इति व्यवस्था। कविः उक्तवान्, कार्यं निदानाद्धि गुणान् अधीते इति। तत्र विशेषगुणानाम् उत्पत्तिम् आचक्षते वैशेषिकाः। ये च स्वसमवेत विशेषण विशिष्टाः स्वाश्रयस्य एकजातीयस्य परिच्छेदकाः ते विशेषगुणाः इति आहुः। विशेषगुणलक्षणम् उच्यते। स्वसमवेत विशेषण विशिष्टाः, स्वसमवेतं यत् विशेषणं, तत्र स्वसमवेतं यत् विशेषणं तद्विशिष्टाः विशिष्टाः स्वाश्रयस्य एकजातीयस्य परिच्छेदकाः। एकत्र समन्वयं करोमि। रूपं विशेषगुणः, रूपं विशेषगुणः, रसो विशेषगुणः, गन्धो विशेषगुणः। रूपे समन्वयं कुर्मः। स्वं रूपं, स्वसमवेतं विशेषणं एकेन्द्रियग्राह्यत्वं। रूपे विशेषणं एक इन्द्रियग्राह्यत्वं। स्वसमवेतं यत् विशेषणं एकेन्द्रियग्राह्यत्वं तद्विशिष्टाः स्वाश्रयस्य रूपस्य आश्रयः यः तस्य रूपाश्रयस्य एकजातीयस्य परिच्छेदकाः। नाम रूपं किं करोति? रूपिणं परिच्छिनत्ति। रूपिणं रूपरहितात् भिन्नं कारयति, भिन्नं ज्ञापयति। ते विशेषगुणाः इत्याहुः। तत्र तर्कसङ्ग्रहदीपिकायाम् अन्ते वर्तते इदं। द्रव्यविभाजक उपाधिद्वय समानाधिकरण आवृत्ति जातिमत् गुणत्वं विशेषगुणत्वम् इति वर्तते। द्रव्यविभाजक उपाधिद्वयं नाम पृथिवीत्वं जलत्वम् इति। तत्समानाधिकरण आवृत्ति जातिमद् विशेषगुणत्वम् इति तत्र वर्तते। तत्र पश्यन्तु, नीलत्वादिकमादाय समन्वयः तत्र उक्तः। तत्र पश्यन्तु, अत्र एवं वदति, स्वसमवेत विशेषण विशिष्टाः।
स्वाश्रयस्य एकजातीयस्य परिच्छेदकाः संयोगादयः तादृशाः न सन्ति। संयोगादयः एतादृशाः न भवन्ति। कुतः? संयोगादयः एकेन्द्रियग्राह्यत्व विशिष्टाः न भवन्ति। संयोगाः त्वगिन्द्रियेणापि गृह्यते, चक्षुरिन्द्रियेणापि गृह्यते। अतः संयोगादयः न विशेषगुणाः इति तत्र उक्तमस्ति। वयं तु भिन्नाभिन्नत्वम् अवयवाविनोः भेदाभेदः अस्माभिः स्वीक्रियते। न हि तन्तुभ्यः शिरःपाण्यादिभ्यः शिरःपाण्यादिभ्यः अवयवेभ्यः निष्कृष्टः पटः देवदत्तो वा प्रतीयते। तन्तुभ्यः निष्कृष्टः पृथक्तया निष्कृष्टः इत्यस्य पृथक्तया इत्यर्थः। एते तन्तवः अयं पटः इति प्रतीयते वा? ये पाण्यादयः शिरः पाण्यादयः अवयवा एते देवदत्तः अयम् इति तु पृथक्तया विविच्य न प्रतीयते। तन्तु पाण्यादयः अवयवा एव पटाद्यात्मना प्रतीयन्ते। विद्यते च देवदत्ते अस्य हस्तः शिरः इत्यादिः कियानपि भेदावभासः भेदोऽपि अस्ति, अभेदः अस्ति, भेदोऽपि अस्ति। अस्य हस्तः अस्य शिरः षष्ठ्या निर्देशः वर्तते। अस्य हस्तः अस्य शिरः इति कियानपि भेदावभासः इत्युक्तम्। तस्मात् अवयवानामेव अवस्थान्तरम् अवयवी न द्रव्यान्तरम्। अवयवाः एव अवस्थान्तरम् आपन्नाः। अवस्थान्तरम् अवस्था नाम आगन्तुकः धर्मः। आगन्तुकः यः अपृथक् सिद्धः धर्मः अवस्था इत्युच्यते। नाम यो धर्मः अयुतसिद्धः भवति अपि च आगन्तुकः भवति सः धर्मः अवस्था इत्युच्यते। मृदः एव घटत्वम् इति नूतनो धर्मः। मृदः एव घटत्वम् इति नूतनो धर्मः इति। तस्मात् अवयवानामेव अवस्थान्तरम् अवयवी न द्रव्यान्तरम्। तयेव हि संयोगविशेषवशात् एकद्रव्यताम् आपद्यन्ते। तन्तवः एव व्यतिशङ्कविशेषभाजः पट इति उच्यन्ते। पटः नाम कः? तन्तु तत्र विलक्षण संयोग विशिष्टाः तन्तवः पटः इति व्यवह्रियन्ते। ज्ञायते वा? तर्हि एतेषां मते अवयवातिरिक्त अवयवी नास्ति वा इति चेत् अवयवाविनोः भेदाभेदः। अवयवी तु स्वीक्रियते यतैः, अवयवी न स्वीक्रियते इति न। तत्र भेदाभेदः यैः उच्यते तैः सामान्यतः भेदः सत्यः, अभेदः व्यवह्रियते एव इति उच्यते कैश्चित्। कैश्चित् अभेदः सत्यः, भेदः व्यवह्रियते। भेदसहिष्णुः अभेदः तादात्म्यम् इति वदन्ति किल, तद् एतेषां पक्षेपि अस्ति। परन्तु भेदसहिष्णुत्वम् अभेदे, अभेदसहिष्णुत्वं भेदे इति पक्षद्वयमपि वर्तते। परन्तु अयं ग्रन्थकारः सहिष्णुत्वं नाङ्गीकरोति। भेदोऽपि वर्तते, अभेदोऽपि वर्तते। सहिष्णुत्वं नाम एकस्मिन् अंशे भ्रान्तिसिद्धत्वं। भ्रान्तिसिद्धत्वम् अत्र तथा नास्ति, अत्र तथा नास्ति, उभयोऽपि स्वीक्रियते यतैः। तदेव अत्र वदति, तस्मात् अवयवानामेव अवस्थान्तरम् अवयवी न द्रव्यान्तरं। तयेव हि संयोगविशेषवशात् एकद्रव्यताम् आपद्यन्ते। एकद्रव्यताम् आपद्यन्ते इत्युक्तौ एकद्रव्यत्वं स्वीक्रियते अनेन। तर्हि अवयवी अतिरिक्तः स्वीक्रियते। तदात्मना च महत्त्वम्, अवयव्यात्मना महत्त्वं पटत्वं च तत्र बिभर्ति। परन्तु एते एव तन्तवः अवयव्यात्मना महत्त्वं पटजातिञ्च बिभ्रतः पटबुद्ध्या गृह्यन्ते। मया उक्तं किल, तन्तवः एव व्यतिशङ्कविशेषभाजः पट इति व्यवह्रियन्ते। व्यवह्रियन्ते इति मया उक्तं, गृह्यन्ते इति उच्यते। तेन
पटात्मना तेषां तन्तूनाम् एकत्वं पटात्मना तेषां तन्तूनाम् एकत्वम् अवयवात्मना तु नानात्वम् उपपन्नम् यथा च शाबलेयोऽयं गौः इत्यत्र गवात्मना गोव्यक्तेः एकत्वं बाहुलेयं योऽयं गौः न शाबलेयः इति बुद्धिः वर्तते तत्र व्यक्त्यात्मना नानात्वं गोः गवात्मना एकत्वं व्यक्त्यात्मना बहुत्वम् एवं किल तद्वत् अत्रापि अवयवात्मना नानात्वम् अवयव्यात्मना पटात्मना तु एकत्वम् इति स्वीक्रियते यदपि कारणगुणाः रूपादयः कार्ये गुणम् आरभन्ते कार्यगुणाः कारणगुणेन भवन्ति इत्युक्ते तदपि गुणद्वयप्रतीत्यभावात् नातीव अस्मभ्यं रोचते गुणद्वयप्रतीतिस्तु नास्ति गुणद्वयप्रतीतिः नास्ति तन्तुषु एते गुणाः सन्ति पटे अयं गुणः वर्तते इति गुणद्वयं प्रतीयते वा तन्तुगुणा एव प्रतीयन्ते पटस्य पृथक् गुणः न प्रतीयते नातीव अस्मभ्यं रोचते यदि हि द्वौ गुणौ प्रतीयेयातां तन्तुष्वेकः पटे च अपरः ततः कार्यकारणभावं प्रतिपद्येयातां न तु गुणद्वयं प्रतीयते तन्तुरूपमेव शुक्लं तन्तुषु पटभावम् आपन्नेषु पटरूपतया प्रतीयते न तु रूपान्तरं स्पष्टमस्ति वा तन्तुरूपमेव शुक्लं रूपमित्यर्थः तन्तुषु पटभावम् आपन्नेषु पटरूपतया प्रतीयते न तु रूपान्तरं यत्रापि नानारूपैः शुक्लकृष्णरक्तपीतैः तन्तुभिः आरभ्यते पटः तत्रापि तये वर्णाः पटगताः प्रतीयन्ते न रूपान्तरम् इतः परं ननु चित्रः पट इति प्रतीयते न तु शुक्लः पीतः इति वा तस्मात् चित्राख्यं रूपान्तरम् अत्र उत्पन्नम् इति तत्र नानारूपैः तन्तुभिः एकः पटः आरभ्यते तत्र नानारूपाणि प्रतीयन्ते नूतनं किञ्चित् रूपं नारभ्यते इति प्रतिज्ञा कृता तत्र वदति तथा कथं चित्रं रूपं किञ्चित् उत्पन्नम् इति स्वीकुर्मः तन्तुषु भिन्न भिन्न रूपेषु सत्सु ततः जायमानः पटः चित्रः भवति चित्रं रूपं तत्र उत्पद्यते इति स्वीकर्तव्यम् तत्र वदति मैवं चित्रं नाम नानारूपम् इत्यर्थः नानारूपं चित्रशब्दो हि नानापर्यायः लौकिकानां प्रसिद्धः नाना अत्र चित्राणि अत्र चित्र इति शब्दः प्रायः न प्रयुज्यते विचित्रा इति शब्दस्तु वर्तते विचित्राः वैचित्र्यं नाम वैलक्षण्यं वैचित्र्यं वैलक्षण्यं भेदः इति पर्यायपदानि तत्र चित्रशब्दो हि नानापर्यायः लौकिकानां प्रसिद्धः अत्र चित्रया यजेत पशुकामः इत्यस्ति किल चित्रया यजेत पशुकामः इत्यत्रापि चित्रा शब्देन नाना इत्येव उच्यते चित्रा इति एकः यागः नास्ति बहवो यागाः चित्रा इति शब्दः बहुयागपरः दधि मधुघृतम् आपोधानाः इति बहूनां यागानां चित्रया इति एकवचनेन निर्देशः वर्तते ततः चित्राख्यम् एकमेव रूपं लोकविरोधादेव अयुक्तम् अंगीकर्तुं यद् वैशेषिकाणां मते चित्ररूपमस्ति दीधितिकारस्तु नाङ्गीकरोति चित्ररूपं नानारूपाणामपि च अवयवभेदद्वारेण एकस्मिन्नपि पटे समवायः न अनुपपन्नः तत्र नैयायिकमते अवयवेभ्यः वस्तुतः भिन्नः अवयवी स्वीक्रियते वयं तु भेदाभेदं स्वीकुर्मः केवलभेदः स्वीक्रियते चेदपि तत्र अवयवभेदद्वारेण एकस्मिन् पटे समवायः भवतु नानारूपाणां अत्र तु समासः कः कर्मधारय समासः नाना च तानि रूपाणि च नानारूपाणि
भिन्न भिन्नानां रूपाणाम् अवयवभेदद्वारेण एकस्मिन् पटे समवायः न अनुपपन्नः। एवमेव संयोगज संयोगः निरस्तो वेदितव्यः। कारणगुणात् कार्यगुणः निषिद्धः। कारणगुणात् कार्यस्य विशेषगुणः जायते इति तु निरस्तम्। सामान्यगुणविषयेऽपि निरासः क्रियते। उदाहरणं संयोगज संयोगः। हस्तपुस्तकसंयोगात् कायपुस्तकसंयोगः। तत्र वैशेषिकमते इदम् अत्यन्तं मुख्यं। द्वित्वे च पाकजोत्पत्तौ विभागज विभागज विभागयोः वा विभागज यस्य न स्खलिता बुद्धिः इति वर्तते कश्चन श्लोकः। द्वित्वं द्वित्वोत्पत्ति प्रकारः पाकज गुणानाम् उत्पत्ति प्रकारः विभागज विभाग विभाग विभागज विभागयोः वा तत्र विभागज विभागः विभागात् हस्तपुस्तक विभागात् कायपुस्तक विभागः भवति इत्येतादृश विषयेषु यस्य बुद्धिः स्थिरा भवति स एव वैशेषिकः। स एव वैशेषिकः। तं वै वैशेषिकं विदुः। परमाणुषु पाकज गुणोत्पत्तिः पाकज प्रक्रिया वक्तव्या। मुक्तावल्यामपि विस्तरेण वर्तते गुणखण्डे। यस्य न स्खलिता बुद्धिः इति उच्यते। तत्र वदति संयोगज संयोगः विभागज विभागः स्वीक्रियते चेत् संयोगज संयोगोऽपि भवति किल। संयोगज संयोगः एतेन निरस्तः वेदितव्यः। संयोगज संयोगः नास्ति। यथा देवदत्त संयोग एव तस्मिन् कुण्डलिनी जाते कुण्डली संयोगो भवति। देवदत्तः कुत्रचित् संयुक्तो भवति। अनन्तरं सा कुण्डलं स्वीकृतवान्। तदानीं देवदत्त संयोगात् कुण्डली संयोगो जायते। देवदत्त संयोगात् कुण्डली संयोगो जायते इति यदि उच्यते तत्र किं भवति। संयोगद्वयम् अस्ति वा? तथा नास्ति। तथा तुरी तन्तु संयोग एव तन्तौ पटभावम् आपन्ने पटतुरी संयोगः भवति। एवं किल। तन्तुषु कार्यं क्रियते। तुरी नाम तमिळ् भाषायां तरि इति वदन्ति किल। तुरी तन्तु संयोगः भवति। पुनः पुनः किमपि करोति सः। करोति चेत् अनन्तरं पटो भवति। तुरी तन्तु संयोगात् पटतुरी संयोगः भवति इति न वक्तव्यम्। तुरी तन्तु संयोगः एव तुरी पट संयोगो जातः। तन्तौ पटभावम् आपन्ने पटतुरी संयोगो भवति न संयोगान्तरम्। प्रतीत्यभावादिति अलम् अतिविस्तरेण। प्रतीत्यभावः तत्र कारणं। पूर्वं तुरी तन्तु संयोगः आसीत्। इदानीं ततः पट तुरी संयोगः जातः इति कोऽपि व्यवहरति वा? तथा किमपि नास्ति। स एव संयोगः इदानीं पट तुरी संयोगः इति व्यवह्रियते इति। तस्मात् अस्त्येव अवयवी वृत्तिस्वावयवेष्वस्य व्यासज्येति प्रदर्शितं तेन अस्ति अवयवी द्रव्यं सामान्यञ्चास्ति सर्वगम् इति। वृत्तिः स्वावयवेषु अस्य व्यासज्य। पूर्वमेव उक्तमस्ति स्वावयवेषु अवयविनः वृत्तिः व्यासज्य भवति। एकस्मिन् अवयवे अवयवी न भवति। वृत्तिः स्वावयवेषु अस्य व्यासज्य इति प्रदर्शितं। व्यासज्य इति प्रदर्शितं तेन अस्ति अवयविद्रव्यं सामान्यञ्चास्ति सर्वगम्। तेन किं ज्ञायते? अवयविद्रव्यम् अस्ति। अवयविद्रव्यं तेन अस्ति। अवयविद्रव्यम् अस्ति। सामान्यं च सर्वगम् अस्ति। सामान्यं सर्वत्र वर्तते। पक्षद्वयमपि उक्तं। सामान्यं सर्वत्र वर्तते। व्यक्तिसम्बन्धो भवति इति एकः पक्षः। सामान्यं सर्वासु व्यक्तिषु वर्तते इति अपरः पक्षः। इति यदस्मिन् विषये तत्र वार्तिककारेण बहु उक्तमस्ति इति व्याख्याने लिखितम्। अत्र वार्तिके वनवादः इति कश्चन वादः वर्तते। आकृतिवादः अनन्तरं वनवादः। तत्र देवताधिकरणे उपात्तं शाङ्करभाष्ये। एवं वा? तत्र वनसेनावत् इति उदाहरणं वनसेनावत् तदेव उदाहरणं। वनसेना वदेव भवति। अतिरिक्तः अवयवी नास्ति इति पूर्वपक्षः। वार्तिककारेण किमुच्यते? अवयवी निराकरणं न क्रियते।
अवयवी तु स्वीक्रियते, भेदाभेदः स्वीक्रियते। वर्ण तत्र भेदाभेदविषये खण्डदेवाचार्यस्तु स्पष्टं न वदति। सः भेदाभेदवादी नास्ति, सः तार्किकवत् भेदवादी। अस्तु, अवयविवादः जातः। इतः परं प्रकृतमनुसरामः। वर्णानाम् अभिधातृत्वम् आकृतेश्चाभिधेयतां कथयित्वाथ सम्बन्ध कथैव प्रकृतोच्यते। औत्पत्तिकस्तु शब्दस्य अर्थेन सम्बन्धः इति आरब्धम्। सम्बन्धः नित्यः इत्युक्तम्। सम्बन्धनित्यत्व कथनकाले शब्दस्यापि नित्यत्वं वक्तव्यं, वर्णानापि नित्यत्वम् उक्तम्, आकृतेरपि नित्यत्वम् उक्तम्, अर्थस्यापि नित्यत्वम् उक्तम्। शब्दस्य अर्थस्य च नित्यत्वम् अस्ति चेदेव शब्दार्थसम्बन्धः नित्यः भवितुमर्हति। तत्र मीमांसकाः वर्णाः नित्याः इति वदन्ति, वेदस्थपदानि च नित्यानि इति वदन्ति, वेदः अपौरुषेयः नित्यः इति वदन्ति। अयं सिद्धान्तः अन्येषां नास्ति। अद्वैतिनः अपि वेदस्य अपौरुषेयत्वं स्वीकुर्वन्ति, विशिष्टाद्वैतिनः अपि वेदस्य अपौरुषेयत्वं स्वीकुर्वन्ति, परन्तु नित्यत्वं न स्वीकुर्वन्ति। वर्णाः परिभाषायाम् उक्तं, वर्णास्तावत् न नित्याः। वेदादिवत् वर्णाः सृष्टिप्रलयवन्तः इति तैरुच्यते। तार्किकवत् वर्णानां क्षणिकत्वम् अद्वैतिभिः नोच्यते। मीमांसकास्तु वर्णाः नित्याः, तत्र पदान्यपि नित्यानि इति वदन्ति। अस्तु, इदानीं सम्बन्धकथैव प्रकृता उच्यते। प्रकृतः सम्बन्धविचारः इदानीं क्रियते। ज्ञाप्यज्ञापकभावश्च सम्बन्धः प्रागुदीरितः। ज्ञाप्यज्ञापकभावः पदपदार्थयोः सम्बन्धः इति पूर्वमुक्तं। तन्नित्यत्वं यदा क्षिप्तं तत्समाधीयतेऽधुना। ज्ञाप्यज्ञापकभावस्य यत् नित्यत्वम् औत्पत्तिकसूत्रेण उक्तं तत् आक्षिप्तं समाधीयते अधुना। एवं हि पूर्वमुक्तं। यस्मात् प्रथमश्रवणे शब्दः अर्थं न प्रत्याययति तस्मात् नास्य स्वाभाविकम् इन्द्रियवत् प्रत्यायकत्वम्। यस्मात् प्रथमश्रवणे शब्दः अर्थं न प्रत्याययति तस्मात् नास्य स्वाभाविकम् इन्द्रियवत् प्रत्यायकत्वम्। प्रथमश्रवणे प्रथमवारं शब्दः अर्थं न प्रत्याययति, अतः इन्द्रियाणां यथा स्वाभाविकं ज्ञापकत्वं प्रत्यायकत्वम् अस्ति तथा नास्ति। प्रथमवारम् अस्माभिः कश्चन शब्दः श्रूयते, वैश्रवणः इति शब्दः श्रूयते इति मन्यताम्। वैश्रवणः नाम कुबेरो वा? परन्तु न ज्ञायते चेत् वैश्रवणशब्दस्य अर्थः। प्रथमवारं सः शब्दः श्रुतः, अस्माभिः न ज्ञातश्चेत् अर्थबोधः न भवति। तर्हि अयं शब्दः स्वाभाविकतया अर्थप्रत्यायकः इति नास्ति। स्वाभाविकं इन्द्रियवत् प्रत्यायकत्वं नास्ति। अस्य अयमर्थः इति केनचित् पुरुषेण कथिते प्रत्याययति, ततो नूनमस्य पुरुषकृतं प्रत्यायकत्वम् इति पौरुषेयः एव सम्बन्धः। वैश्रवणशब्दस्य कुबेरः अर्थः इति कश्चन पुरुषः वदति। तथा सति अयं किं करोति? ओहो, वैश्रवणशब्दः यदा कदाचित् श्रूयते चेत् कुबेरः इति प्रत्येतव्यम् इति जानाति। एवञ्च अयं सम्बन्धः पुरुषकृतः इति अयं जानाति। सम्बन्धस्य पौरुषेयत्वं वर्तते इति पूर्वपक्षः तत्र विधीयते। न हि अस्य अयमर्थ इति सम्बन्धकरणमिदं प्रसिद्धसम्बन्धकथनं हि एतत्। तत्र अयं सम्बन्धं न करोति पुरुषः। अत्र ग्रामः कुत्र अस्ति इति कश्चन पृच्छति, ग्रामः कुत्र अस्ति इति कश्चन पृच्छति, श्रीरङ्गे स्थित्वा पृच्छति, उत्तमर्कोविल् कुत्र अस्ति इति। उत्तमर्कोविल् इति किञ्चित् क्षेत्रं कुत्र अस्ति इति पृच्छति। अयं न जानाति। उत्तमर्कोविल् तत्र उत्तरकावेरी वर्तते, ततः तस्मिन् भागे प्रतिभागे वर्तते इति कश्चन वदति इति मन्यताम्। सः किम् उत्तमकोविल् सृष्टवान् वा? वर्तमानम् उत्तमकोविल् नामकं क्षेत्रं सः वदति तावदेव। तद्वत् सम्बन्धः अनेन न कृतः।
प्रसिद्धं सम्बन्धं सः वदति। कथम् अवगम्यते? अर्थान्तरकथने बहुभिर्निवारणात् अस्य अयम् अर्थः इति कश्चन वदति, तच्छ्रुत्वा अयं बुध्यते, अनेनैव अयं सम्बन्धः कृतश्चेत् अन्यैरपि किमर्थं स्वीकर्तव्यम्? येन पुरुषेण अयं सम्बन्धः कृतः तद्भिन्नपुरुषैः अयं सम्बन्धः न कृतः किल, तैः न स्वीकर्तव्यः स्यात्, परन्तु सर्वैरपि स्वीक्रियते, लोके सर्वैरपि स्वीक्रियते किल। यदि अर्थान्तरम् उच्यते तर्हि निवारणं क्रियते, तर्हि सम्बन्धस्तु प्रसिद्धः, कोशादिना प्रसिद्धः। सर्वज्ञ सुगतो बुद्धः धर्मराजः तथागतः, तथागतः इति तस्य नाम, तथागतः बुद्धः। तथागतः इति शब्देन अन्यः कश्चन वक्तव्यः इति कश्चन वदति इति मन्यताम्। अयं तथा बुध्यते चेत् जनाः सर्वेपि निवारणं कुर्वन्ति। अरे कोशे स्पष्टम् उक्तमस्ति तथागतो नाम बुद्धः इति। यो हि कश्चित् कस्मैचित् गोशब्दस्य अश्वं गवयं वा अर्थमाह तम् अन्ये बहवो निवारयन्ति नायमस्यार्थः सास्नादिमान् अस्यार्थः। स्पष्टमस्ति वा? सम्बन्धक्रियापक्षे च देवदत्तादिवत् येनैव सम्बन्धः क्रियते स एवार्थ इति निवारणं नोपपद्यते। सम्बन्धः क्रियते इति पक्षे देवदत्तादिवत् येनैव सम्बन्धः क्रियते स एवार्थः इति निवारणं नोपपद्यते। येनैव सम्बन्धः क्रियते स एवार्थः इति हेतोः निवारणं नोपपद्यते सम्बन्धकरणपक्षे। तस्मात् न तावत् अर्वाचीनाः पुरुषाः अस्य शब्दस्य अयमर्थ इति वदन्तोपि तत्सम्बन्धकर्तृत्वेन आशङ्कनीयाः। स्पष्टमस्ति, एते सम्बन्धकर्तारः न सन्ति अर्वाचीनाः। यदि परम् एवं स्यात्, यदि एवं स्यात् सर्गादिकाले भगवता प्रजापतिना सर्वमेव स्थावरजङ्गमं धर्माधर्मौ च सृष्ट्वा संव्यवहाराय च शब्दानामर्थैः सम्बन्धं कृत्वा धर्माधर्म प्रतिपादनाय च कृतसम्बन्धैः पदैः वेदान् कृत्वा आत्मजेभ्यः मरीच्यादिभ्यः शब्दार्थसम्बन्धो वेदाश्च प्रतिपादितास्तैः अपि अन्येभ्यः तैरपि अन्येभ्यः इत्येवं पूर्वपूर्वेभ्यः प्रतिपद्य उत्तरोत्तरेषां शब्दार्थप्रतिपत्तिर्व्यवहारश्चेति तदपि अयुक्तम्। नैयायिकमतमिदं नैयायिकमतम् इव यदि परम् एवं स्यात् सर्गादिकाले भगवता प्रजापतिना। नैयायिकमते प्रजापतिः शिवः विष्णुः इत्यादि भेदः न स्वीक्रियते, तैः ईश्वरः कश्चन स्वीक्रियते तावदेव प्राचीनग्रन्थेषु। तत्र सृष्टिकाले भगवान् प्रजापतिः किं करोति? सर्वमेव स्थावरजङ्गमं सृजति धर्मधर्मौ च सृष्ट्वा। धर्मधर्मौ च सृष्ट्वा नाम पुण्यं पापं च सृजति इत्यर्थः। पुण्यं पापं किमर्थं सृजति? पुण्यं पापं च सृजति तत् संव्यवहाराय च। अनन्तरं सम्यक् व्यवहारः कर्तव्यः। संव्यवहार इति संशब्दः व्यवस्थितपरः, विधानं संविधानं, व्यवहारः संव्यवहारः, व्यवस्थितव्यवहारः। व्यवस्थितव्यवहारः अपेक्षितः किल। घटशब्दे श्रुते घट एव बोद्धव्यः, पटशब्दे श्रुते पट एव बोद्धव्यः, अयमेव संव्यवहारः। तदर्थं किं कर्तव्यं? शब्दानाम् अर्थैः सम्बन्धः कृतः केन? प्रजापतिना। अनन्तरं धर्माधर्म प्रतिपादनाय च कृतसम्बन्धैः पदैः वेदान् कृत्वा। तत्र एतानि पदानि कृतसम्बन्धानि, एतानि पदानि कृतसम्बन्धानि जातानि। एतैः कृतसम्बन्धैः पदैः धर्माधर्म कृतसम्बन्धैः पदैः धर्माधर्म प्रतिपादनं कृतम्। एतानि पदानि कृतसम्बन्धानि सन्ति, तानि पदानि संकलय्य वेदाः कृताः। तैः वेदैः धर्माधर्मौ प्रतिपादितौ। प्रथमतः पदानां सम्बन्धः कृतः। सर्वाणि इदानीं सम्बन्धः कृतः इत्युक्तौ कोशः जातः। अनन्तरं तानि पदानि संकलय्य वेदः
भगवता निर्मितः। किमर्थं धर्माधर्म प्रतिपादनाय अयं धर्मः अयम् अधर्मः इति प्रतिपादयतु। एतत् सर्वं कृत्वा वेदाः आत्मजेभ्यः मरीच्यादिभ्यः एते वेदाः दत्ताः। आत्मजेभ्यः मरीच्यादिभ्यः शब्दार्थ संबंधः वेदाश्च प्रतिपादिताः। शब्दार्थ संबंधः वेदाश्च आत्मजेभ्यः मरीच्यादिभ्यः शब्दार्थ संबंधोऽपि दत्तः, वेदाश्च दत्तः। तत्र किं भवति, वेदाः दत्ताः, इदानीन्तनकाले की इति वदन्ति किल, तद्वत् शब्दार्थ संबंधः दत्तः, वेदाः दत्ताः, सः मरीच्यादिः शृणोति, अर्थः न ज्ञायते, तदानीं वेदार्थ संबंध शब्दार्थ संबंधोऽपि दत्तः। अयं कोशः वर्तते, इमं कोशं दृष्ट्वा वेदार्थं जानीहि इति। ते मरीच्यादयः किं कृतवन्तः, अन्येभ्यः कृतवन्तः, पूर्वपूर्वेभ्यः प्रतिपद्य उत्तरोत्तरेषां शब्दार्थ प्रतिपत्तिः व्यवहारश्च इति। तदपि अयुक्तम्, इदमपि अयुक्तम्। इत्थं भावे प्रमाणाभावात्। एतादृश प्रक्रिया भवता उक्ता किल, तत्र किमपि प्रमाणं नास्ति। कस्य इयं प्रक्रिया? वस्तुतः नैयायिकानाम् इयं प्रक्रिया नास्ति खलु। नैयायिकवदेव एवं। तत्र मायावत् समयादयः इति तत्र उदयनाचार्यः वदति। उदयनाचार्यात् प्राचीनः अयं ग्रन्थकारः, तत्र प्राचीनैः तथा उक्तमस्ति। उदयनाचार्योऽपि तत् स्वप्राचीनमतं किल वदति। तत्र ईश्वरः जगत् सृजति, सृष्ट्यादौ शब्दार्थसम्बन्धं बोधयति ते स्वीकुर्वन्ति, परन्तु मरीच्यादयः प्रजापति इति शब्दाः तत्र न सन्ति, तावदेव। तदपि अयुक्तम्। इत्थं भावे प्रमाणाभावात्, इत्थं भावे प्रमाणाभावात्। एवम् अस्ति, तत्र किं प्रमाणम्? इत्थं भावे प्रमाणाभावात्। एतादृश प्रक्रिया भवता उक्ता किल, तत्र प्रमाणं नास्ति। प्रथमश्रुतौ अप्रतीतिरेव प्रमाणं। प्रथमवारं श्रुतं चेत् न ज्ञायते किल इति चेत् कुत्र सामयिकत्वे। प्रथमश्रुतौ अप्रतीतिरेव प्रमाणं सामयिक प्रमाणम् इति वक्तव्यं, परन्तु सामयिकत्वे हि अप्रतिपन्नसमयानाम् अप्रतीतिः, प्रतिपन्नसमयानाञ्च प्रतीतिः देवदत्तादिशब्दवत् उपपन्ना भवति। तत्र वदति इदमेव प्रमाणं। प्रथमश्रुतौ अप्रतीतिरेव प्रमाणं सामयिकत्वे हि। तत्र वैशेषिकसूत्रं सामयिकत्वात् शब्दात् अर्थसम्प्रत्ययः इति न्यायसूत्रमपि अस्ति। सामयिकत्वात् इति समयः नाम सङ्केतः। तत्र सामयिकत्वे हि केनचित् सङ्केतः कृतः इति स्वीक्रियते चेत् अप्रतिपन्नसमयानाम् अप्रतीतिः। यः समयं न जानाति, गोशब्देन सास्नादिमान् बोद्धव्यः इति समयं यः न जानाति, गोशब्देन सास्नादिमान् बोद्धव्य इति समयं यः न जानाति, तस्य बोधः न भवति। यः जानाति सः अवगच्छति। गौः इत्युक्तौ स्वाभाविके तु प्रत्यायकत्वे, प्रथमश्रवणेऽपि प्रतीतिः स्यात्। प्रत्यायकत्वं यदि स्वाभाविकम्, औत्पत्तिकम् इत्यस्य स्वाभाविकम् इत्यर्थः। औत्पत्तिक इति नित्यं ब्रूमः इति भाष्यं वर्तते। फलितार्थकथनम्। उत्पत्तिर्नाम स्वभावः इति व्याख्यानं कृतमस्ति। अतः स्वाभाविके तु प्रत्यायकत्वे प्रथमश्रवणेऽपि प्रतीतिः स्यात् इति चेत् न, स्वाभाविकमपि प्रत्यायकत्वम् अवगतं सत् अर्थप्रतिपत्तौ निमित्तं न अप्रतिपन्नमिति युक्तैव प्रथमश्रवणे अर्थस्य अप्रतीतिः। स्वाभाविकमपि प्रत्यायकत्वम् अवगतं सत्, स्वाभाविकमपि प्रत्यायकत्वम् अवगतं सत् अर्थप्रतिपत्तौ निमित्तम्। अवगतं वा? स्वाभाविकमपि प्रत्यायकत्वम् अवगतं सत् अर्थप्रतिपत्तौ निमित्तं। न्यायमानं हेतुः। प्रत्यायकत्वं स्वाभाविकम् अस्ति, न अप्रतिपन्नमिति युक्तैव प्रथमश्रवणे अर्थस्य अप्रतीतिः। तत्र इन्द्रियम् अस्ति, इन्द्रियस्य अर्थप्रत्यायकत्वं स्वाभाविकं, परन्तु इन्द्रियस्य ज्ञानं नापेक्षितम्। इन्द्रियस्य ज्ञानं नापेक्षितं, तद् ज्ञायमानं न करणम्। इदं तु ज्ञायमानं हेतुः भवति। न च सर्गादिर्नाम कश्चित् कालोऽस्ति, तदेव वदति।
उदयनाचार्येण उक्तं सर्गप्रलयसम्भवात्, सर्गप्रलयसम्भवादिति सृष्टिं प्रलयञ्च सः साधयति। अयं ग्रन्थकारः वदति सर्गप्रलय विषये अस्य सर्गप्रलयो नस्तः, सर्गादिर्नाम कश्चित् कालोऽस्ति, सर्वदा हि ईदृशमेव जगदिति दृष्टानुसाराद् अवगन्तम् अवयूहितं अनीदृशं जगत् न कदाचित् अनीदृशं जगत्, न कदाचित् अनीदृशं जगत्। तदेव अत्र वदति सर्वदा हि ईदृशमेव जगदिति दृष्टानुसाराद् अवगन्तुम् उचितम्। अद्य एवम् अस्ति, ह्यः एवम् आसीत्, ततः प्राग् एवमेव आसीत्, न तु सकालः अभूत् यदा सर्वमिदं नासीदिति प्रमाणाभावात्। उदयनाचार्यः इदं सर्वं तु समर्थयति, सर्वमिदं नासीदिति सर्गप्रलयसम्भवादिति तस्य विवरणम् अस्ति द्वितीयस्तबके उदयनाचार्य उक्तमस्ति। मंत्रार्थवाद इतिहास पुराणादि प्रमाणम् इति चेत्, मंत्राः अर्थवादाः इतिहासः पुराणानि च प्रमाणम् इति चेत् न वेदानां पौरुषेय संबन्धापेक्षाणां स्वयं च पौरुषेयाणां शाक्यादि ग्रन्थवत् अतीन्द्रियार्थे प्रामाण्य असंभवात्। वेदाः यदि पौरुषेयं संबंधम् अपेक्षन्ते तर्हि किम् आयाति? संबंधः पौरुषेयः, वेदोऽपि पौरुषेयः किल। सः प्रजापतिः वेदं सृष्टवान् किल। वेदानां स्वयं च पौरुषेयाणाम् अतीन्द्रियार्थे प्रामाण्यं कथं भवितुमर्हति? एते मीमांसकाः एवम् अभिप्रयन्ति, पुरुषस्य अतीन्द्रियार्थदर्शित्वं नास्ति इति। अतीन्द्रियार्थदर्शित्वं पुरुषस्य नास्ति। धर्मस्तु अतीन्द्रियः, अतीन्द्रिये धर्मे कथं पुरुषकृतिः प्रमाणं भवितुमर्हति? अतः वेदस्य पौरुषेयत्वं न स्वीकर्तव्यम्। अतीन्द्रियार्थे प्रामाण्य असंभवात्। शाक्यादिग्रन्थवत्, शाक्यग्रन्थो नाम बौद्धग्रन्थः। बौद्धग्रन्थ वदति बौद्धग्रन्थः अप्रमाणं कुतः? बुद्धेन निर्मितं तत्शास्त्रं, तन्मतं बुद्धेन निर्मितः सा ग्रन्थः अप्रमाणं। तत्र शाक्यग्रन्थेषु इदं लिखितमस्ति बुद्धः सर्वज्ञः इति। तत्र एतेषाम् अनौचित्यं भाति। सर्वज्ञः कथं मनुष्यः भवति? बुद्धः सर्वं साक्षात् वेत्ति इति अनुमानम् उक्तमस्ति तत्र धर्मकीर्तिना, तद् खण्डितमस्ति मीमांसकैः। बुद्धः सर्वं साक्षात् वेत्ति इति एतैः न स्वीक्रियते। एवञ्च शाक्यग्रन्थः मनुष्यनिर्मितः यथा वा अप्रमाणं, तथा पुरुषनिर्मितः वेदः अप्रमाणं स्यात्। तद् अप्रामाण्ये च तन्मूलानां धर्मशास्त्रादीनां दूरनिरस्तमेव प्रामाण्यम्। यदि वेदः अप्रमाणं, तत्र वेदमूलकानि धर्मशास्त्राणि अप्रमाणानि भवेयुः। सर्वाभावे च सृष्टिरपि न सम्भवति। धर्मशास्त्रमपि अप्रमाणं, सर्वम् अप्रमाणं भवति चेत् सृष्टिः कथं भवति? मृत्तन्त्वाद्युपादानेन हि घटादीनि उपादीयन्ते, सर्वाभावैः केन उपादानेन सर्वमिदम् उपादेयम् इति। तत्र सर्वाभावे च सृष्टिरपि न सम्भवति इति। सर्वाभावे इत्यस्य अर्थः सृष्टेः प्राक् किमपि नास्ति इति भवता उच्यते। सृष्टेः प्राक् किमपि नास्ति चेत्, मृत् नास्ति चेत् यथा वा घटः न उपादीयते, तद्वत् किमपि नास्ति चेत् कथं सृष्टिः जाता? श्लोकः व्याख्याने उपात्तः वर्तते, यदा सर्वमिदं नासीत् क्वावस्था तत्र गम्यतां, प्रजापते क्व वा स्थानं किं रूपं च प्रतीयतां, प्रवृत्तिः कथमाद्या च जगतः सम्प्रतीयते, शरीरादेर्विनाशास्य कथम् इच्छापि सर्जने। तत्र शरीरमपि प्रथमतः शरीरं कथं प्रजापतेः जातं? तस्य मातापितरौ न स्तः। एवं मृत्तन्त्वादि उपादानेन हि घटादीनि उपादीयन्ते, सर्वाभावैः केन उपादानेन सर्वमिदम् उपादेयम्। उपादानम् उपादेयम् इति उक्तं किल। पूर्वं किमपि नासीत् चेत्
पूर्वं किमपि नासीत् चेत् कस्मात् किं भवति इति स्यान्मतम् आत्मैवेकः जगदादौ आसीत् स एव स्वेच्छया व्योमादिप्रपञ्चरूपेण परिणमति बीजमिव वृक्षरूपेण चित् एकरसं ब्रह्म कथं जडरूपेण परिणमति चेत् न परमार्थतः परिणामं ब्रूमः। तत्र अद्वैतिनां पक्षं वदति आत्मैवेकः जगद आदौ आसीत्, आदौ आत्मैव आसीत्, आत्मैवेदमग्र आसीत् इति वर्तते किल, आसीत् सः एव स्वेच्छया, सः आत्मा स्वेच्छया व्योमादि प्रपंचरूपेण परिणमति इति बीजमिव वृक्षरूपेण। तत्र चिदेकरसं ब्रह्म कथं जडरूपेण परिणमति इति मध्ये प्रश्नः। परमार्थतः परिणामं ब्रूमः न, किन्तु अपरिणतमेव परिणतवत् एकमेव सत् अनेकधा मुखमिव आदर्शादिषु आदर्श कृपाणादिषु एकमेव मुखम् अनेकधा दृश्यते तद् अविद्यावशात् विवर्तमानम् इत्यस्य कोऽर्थः भ्रांति विशेष्यम् इत्यर्थः। विवर्त शब्दस्य भ्रांति विशेष्यः इत्यर्थः। ब्रह्म विवर्तते, ब्रह्म जगदाकारेण विवर्तते इत्यस्य जगत् प्रकारक भ्रांति विषयः ब्रह्म इत्यर्थः। अतएव विवर्त परिणाम शब्दयोर्भेदः। अविद्यावशात् विवर्तमानम् आत्मैव आत्मानं चिद्रूपं जडरूपम् इव अविद्या। तत्र पश्यति आत्मानं स्वं चिद्रूपं जडरूपम् इव इवेति अलीके तुच्छत्वे। वस्तुतः जडरूपत्वं नास्ति आत्मनः, जडरूपम् इव अद्वितीयं सद्वितीयम् इव यत्र हि द्वैतम् इव भवति, इव शब्दः तत्र उक्तः। इवेति अलीके, वस्तुतः द्वैतं नास्ति इति अभिप्रायः। सद्वितीयम् इव पश्यति, सेयम् अविद्योपादाना, एवं सेयम् अविद्या उपादानं भवति। ब्रह्म तु अविद्या परिणामी उपादानं भवति, ब्रह्म विवर्तोपादानम् इत्युच्यते किल। सेयम् अविद्योपादाना स्वप्न प्रपंचवत् महदादि प्रपंच सृष्टि। अविद्योपादान इति बहुव्रीहि भाति, बहुव्रीहि समासः। अविद्या उपादानं यस्याः प्रपंच सृष्टेः महदादि प्रपंच सृष्टिः अविद्या उपादाना। स्वप्नादि प्रपंच, स्वप्न प्रपंचवत्, स्वप्न प्रपंच विषये मिथ्यात्वं तु सर्वसिद्धम् इति। तथा च सर्वं खल्विदं ब्रह्म आत्मैवेदं सर्वं नेहनानास्ति किंचन इत्यादयः बहवः अद्वैतवादाः। सर्वं खलु इदं ब्रह्म आत्मैवेदं सर्वं नेहनानास्ति किंचन इह ब्रह्मणि नाना भेदः नास्ति इत्यर्थः। तथा इंद्रो मायाभिः पुरुरूपयीयते इति भेदावगतेः व्यक्तमेव माया निबन्धनत्वं दर्शितं। भेदावगतिः कथम् इति चेत् मायाभिः, माया हेतुना पुरुरूपः विस्तृत रूपः बहु प्रकारः ईयते इत्युक्तं। भेद ईयते ज्ञायते। तत्र इन्द्रः मायाभिः, तत्र मायाभिः बहुवचनं किमर्थं, तत्र मायया इत्येव अर्थः। बहुत्वं तत्र न विवक्षितं, पाशाधिकरणन्यायः अत्र विवक्षितः। इन्द्रः मायया बहुधा प्रकाशते इत्यर्थः। तथा लोकास्तं परादुः योऽन्यत्र आत्मनः लोकान् वेद इति नानात्मदर्शने निन्दा भवति। लोकास्तं परादुः इति व्यत्ययश्छन्दसि निन्देयुः इत्यर्थः। निन्दन्ति निन्देयुः इत्यर्थे परादुः। परादात् इति एकवचने प्रयोगः, परादुः इति बहुवचने प्रयोगः। यः अन्यत्र आत्मनः लोकान् वेद, आत्मनः अन्यान् लोकान् वेद। अन्यत्र इत्यस्ति किल, त्रल् भवति सर्वस्मिन् अपि विभक्त्यर्थे त्रल् भवति। आत्मनः अन्यान् लोकान् यः वेद मृत्योस्व मृत्युमाप्नोति यः इह नाना इव पश्यति। नानात्वदर्शनं
संसारात् संसार प्रापकं भवति। सर्वमिदम् अद्वितीयमेव ब्रह्म पारमार्थिकं भेददृष्टिश्च अविद्योपादाना इत्येतमर्थं प्रकटयति इति अद्वैतिनां पक्षः। किमिदानीम् असन्नेवायं प्रपञ्चः इति तस्य निराकरणं करोति श्वः।